अथ शीतलाष्टकम्। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते। यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम्। शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रानौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां। यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते। शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धाभक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते। यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम्। शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रानौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां। यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः
उपसर्गविनाशाय परं स्वस्तश्चयनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते। शीतला अष्टकमे वेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां। यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते। यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम्। शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्वितैः। उपसर्गविनाशाय परं स्वस्तश्चयनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते। शीतला अष्टकमे वेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां। यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते। यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम्। शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां
त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां संचिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम् शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां संचिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चित्त
यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम् शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धाभक्तियुताय वै ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम् शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च
शीतलारुङ्ग न जायते शीतला अष्टकमे वेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम् शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम् न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्वितैः उपसर्गविनाशाय परं स्वस्तश्चयनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते शीतला अष्टकमे वेदं न देयं यस्य कस्यचित् दातव्यं स सदा तस्मै श्रद्धा भक्तियुताय वै। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत् शीतले शीतले चित्त यो ब्रूयाद्राह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यते यस्त्वामुदकमध्ये तु घृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषस्त्वामाहुर्जीवनौषधम् शीतले तनुजां रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेका अमृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम् न मन्त्रानौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिं हृन्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा
विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः। उपसर्गविनाशाय परं स्वस्तश्चयनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्धभश्चैव खरो वैशाखनन्दनः। शीतलावाहनश्चैव दुर्वाकन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्ग न जायते। शीतला अष्टकमेवेदं न देयं यस्य कस्यचित्। दातव्यं स सदा तस्मै श्रद्धाभक्तियुताय वै। इति श्री स्कन्दमहापुराणे शीतलाष्टकस्तोत्रम्।